ॐ मङ्गलं देशिकेन्द्राय जमिनं चक्रवर्तिने पराश्वक्तिस्वरूपिण्यै देवै भवतु मङ्गलम्। श्वत्तशन्धश्वभक्तश्व खुदिरामश्वशूनवे गदाधराय मेदिन्यम् अवतीर्णाय मङ्गलम्। गदाधरशूनाम्ने च भक्त्या वेष्टित चेतसे अनाद्रितान्यविद्याय मङ्गलं ब्रह्मचारिणे। भवतारणदक्षया श्वन्निधौ दक्षिणेश्वरि अपूर्वकालिका पूजा निरतयास्तु मङ्गलम्। मथुरानाथ विश्वास सेवानिर्वीच चेतसे तपश्वरनशीलायो जगीषयास्तु मङ्गलम्। साधक बैजस्वन्दिष्ट शर्वस्नायो शुभर्तने शर्वतन्त्र शतन्त्रायो नित्यसिद्धाय मङ्गलम्। तपसी ब्रह्मचार्ये च या श्वशोषः धर्मिणी तश्वस्वी शारदा देव्या भद्रे भवतु मङ्गलम्। तोतापुरी यदि प्राप्त चरमाश्रमहेतुके समाधौ निर्विकल्पाख्ये सुदीर्घस्थाय मङ्गलम्। स्थितायो मातुरा देशा जगदुद्धारकारणात् पूर्णहन्ता स्थितौ भाव मुखे भवतु मङ्गलम्। पश्वते मातरं स्त्रीषु मृत्पिण्डं काञ्चनं तथा सर्वभूतेषु च ब्रह्म मायातीताय मङ्गलम्। सदारोहोऽपि विरक्तनं जतिनं पुरतस्तु यः सदाशिवस्वरूपायो तस्मै भवतु मङ्गलम्। ब्रह्मनन्दादिशिष्यगण पूज्यपदायते तेषु दीप्तात् बोधायो परमहंसाय मङ्गलम्। गर्जदेदान्तसिंहेनो विवेकानन्दरूपिणम् अपस्थो निर्दभुर्जेनो करितास्मै च मङ्गलम्। संसारो सागरतारो सेतुभूताङ्घ्रिनेरवे गुरवे सर्वलोकानं रामकृष्णाय मङ्गलम्। ॐ स्थापकाय च धर्मस्व सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय मङ्गलम्। मङ्गलं गुरुदेवायो देवै मात्रे च मङ्गलम्। मङ्गलं भक्तवृन्देभ्यो सर्वलोकाय मङ्गलम्। ॐ श्री श्री गुरुमहाराज जी की जय। हरि ओं तत्सत्।